वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य लघुशब्देन्दुशेखरे शब्दाधिकारे अजन्तभागे ङे राम्नज्याम्नीभ्यः अचिश्नुधातु भ्रुवाम् एरणैकाचो संयोगपूर्वस्य न भूसुधियोः इति सूत्राणि अधिकृत्य पाठयामि। अस्य पाठस्य मुख्याः अंशाः भवन्ति आमः बाधकस्य प्रवृत्त्युत्तरम् आटः प्रवृत्तिः कथम्, एकः आगमः भवति अन्यः आदेशः भवति, अनयोः बाध्यबाधकभावः कथमिति विचारः। द्वितीयः अंशः येन न प्राप्ते यो विधिरारभ्यते स तस्य बाधको भवति इति न्यायः। अस्य न्यायस्य बीजं किम्? निरवकाशाः विधयः सावकाशान् विधीन् बाधन्ते इति अन्यः न्यायः। तस्य बाधकता बीजं किम् इति विचारः। तृतीयः अंशः अचिश्नुधातु भ्रुवाम् इति सूत्रस्य यथाशेखरं व्याख्यानं, धातोः कार्यमुच्यमानं तस्याः परिभाषायाः विवरणं, ततः एरणैकाचो संयोगपूर्वस्य इति सूत्रस्य व्याख्यानेन साकम् असंयोगपूर्वः स च पर्युदासः भवितुमर्हति, प्रसज्य प्रतिषेधोपि भवितुमर्हति। अनयोः कः ग्राह्यः, मूले किमुक्तं, शेखरे किमुक्तम् इति विवरणम्। तदुत्तरं गतिकारकेतरपूर्वपदस्य यन्नेष्यते इति वार्तिकस्य व्याख्यानं। तस्मिन् सन्दर्भे दुर्धियः वृश्चिकभियः तत्र तादृश प्रयोगोपपत्तिः कथमिति यथामूलं विचारः। अन्तिमः अंशः न भूसुधियोः इति निषेधसूत्रं यद्वर्तते यनादेश विषेधकं तस्य व्याख्यानम्। एते अस्य पाठस्य मुख्याः अंशाः भवन्ति। उपोद्घातः बहुश्रेयस्याम्, बहुश्रेयसी शब्दः, षष्ठी बहुवचनम्, आम् प्रत्ययः। अत्र ङेराम् नद्याम् नेभ्यः अनेन सूत्रेण ङेः आम् प्राप्नोति, ह्रस्वनद्या पो नुट् नुडागमः प्राप्नोति। प्रकृते नुटं बाधित्वा ङेराम् नद्याम् अनेन सूत्रेण आम् प्रवर्तते। तदुत्तरं पुनः नुडागमः कुतो न भवति इति प्रश्नः। सकृद्गतिन्यायेन एकवारं बाधितः नुट् पुनः न प्रवर्तते। निरवकाशत्वात् आमः आडपवादत्वम् उक्तम्। आमः आडपवादत्वम्। एकः आगमः भवति, अन्यः आदेशः भवति, अनयोः विरोधः नाम बाध्यबाधकभावः कथमिति विचारः। अर्थात् आगम आदेशयोरपि बाध्यबाधकभावः भाष्यारूढः इति प्रतिपाद्यते पाठनसन्दर्भे। तदुत्तरं तक्रकौण्डिन्यन्यायः एकः, माठरकौण्डिन्यन्यायः अपरः। एवं रीत्या लौकिकं न्यायद्वयं वर्तते। तत्र येन न प्राप्ते यो विधिरारभ्यते इति न्यायः वर्तते किल, तस्य न्यायस्य बाधकता बीजं किम्? अयम् अपवादपदार्थः अथवा अस्य बाधकत्वेन व्यवहारो वा इति विचारः। अस्य न्यायस्य तदप्राप्तियोग्ये अचारितार्थ्यं बाधकता बीजम्। ततः एकविभक्ति च पूर्वनिपाते
इति सूत्रे शास्त्रीयमेव उपसर्जनं न तु अप्रधानरूपम् इति विषयस्य उपपादनम्। अचिष्णुधातुभ्रुवां युवोर्यङ् वङौ इति सूत्रस्य व्याख्यानं। तत्सन्दर्भे धातुत्वादेव सिद्धे भ्रूग्रहणं व्यर्थं किल, तस्यापि धातुत्वं धातुग्रहणेनैव सिद्ध्यति इति शङ्का, तस्याः समाधानं। तत्र धातोरुच्यमानं कार्यम् इति परिभाषायाः विवरणं। धातोरुच्यमानं कार्यं तत् प्रत्यये भवति इति परिभाषा विरोधः। तत्र परिभाषायाः अनित्यत्वं प्रतिपाद्यते। तदुत्तरं येरनेकाचो संयोगपूर्वस्य धात्ववयव संयोगपूर्वः न भवति इति मूले लिखितं कौमुद्यां न भवति इत्युक्तत्वेन अयं प्रसज्यप्रतिषेधः इति भ्रमः जायते। नात्र प्रसज्यप्रतिषेधः किन्तु पर्युदासः इति शेखरे विस्तृततया विवेचनं कृतम्। गति कारकेतरपूर्वपदस्य यन्नेष्यते इति वार्तिकम्। यदि गति कारकेतरपूर्वपदस्य यन्नेष्यते इति वार्तिकं स्वीक्रियेत तर्हि दुर्धियः वृश्चिकभियः अत्रापि अत्र यं कथं यन् प्रवर्तेत किल, एवं रीत्या शङ्का, तस्याः समाधानं। वृश्चिकभिः हेतुत्व अविवक्षायां, नाम केन सूत्रेण अपादान संज्ञा, भेत्रार्थानां भयहेतुः। तत्र यदि हेतुत्वं न विवक्ष्यते तदानीं शेषे षष्ठी विभक्तिः वृश्चिकस्य भीः। अन्तिमः अंशः न भू सुधियोः अचीत्यनुवर्तते सुपि अजादौ सुपि अनेन सूत्रेण निषेधः। तस्य विवरणं। सखी शब्दः कथम् ईकारान्तः सखी शब्दः इत्युक्तौ सखीयतेः क्विपि सखी शब्दः निष्पन्नः भवति। तस्य प्रक्रिया कथं, तत्र विशेषाः के इति विचारः। ङेरां नद्यां नेभ्यः ङेः आम् नद्यां नेभ्यः अर्थात् नद्यन्तात् आबन्तात् निशब्दाच्च परस्य ङेः आम् आदेशः विधीयते। अत्र ङेः इत्युक्तं ङे इत्युक्तौ तत्र चतुर्थी विभक्तिः एकवचनं वा अथवा ङि इति सप्तमी विभक्तिः एकवचनं वा इति संशयः। व्यवस्थायामसंज्ञायां व्यवस्थायाम् इत्यादि निर्देशाः वर्तन्ते। तादृशनिर्देशमूलकात् व्याख्यानात् अत्र ङि इति सप्तम एकवचनस्यैव ग्रहणं। बहुश्रेयस्यां बहुश्रेयसी शब्दः सप्तमी विभक्तिः एकवचनं ङि प्रत्ययः ङेः आमादेशः बहुश्रेयसी आम्। अत्र ह्रस्वनद्यापो नुट् नुडागमः प्रवर्तते। एवं आण्नद्याः आडागमः प्रवर्तते। उभयोः प्रवृत्तयोः परत्वात् नुटं बाधित्वा आण्नद्याः आडागमः कृतः। आटस्य वृद्धिः बहुश्रेयसी आम्। इदानीं नुडागमः कुतो न भवति इति प्रश्नः। सकृद्गतौ विप्रतिषेधे यद्बाधितं तद्बाधितमेव। अतः एकवारं बाधितः नुडागमः पुनः न प्रवर्तते। अत्र आक्षेपः क्रियते ङेरां नद्यां नेभ्यः इति आम् प्रवर्तते। आण्नद्याः आडागमः प्रवर्तते।
आन्नद्याः इति आटः अपवादभूतः ङेरां नद्यां नीभ्यः इति आम्। एवञ्च अपवादत्वात् प्रथमतः ङेः आम् कृतः। बहुश्रेयसी आम् एवं वर्तते। आन्नद्याः इति उत्सर्गस्य आटः यदि प्रवृत्तिः तर्हि आटाव्यवधानं वर्तते। तर्हि ङेरां नद्यां नीभ्यः इति आमः प्रवृत्तिः नास्ति, अर्थात् निरवकाशत्वं। निरवकाशत्वात् आम् अपवादभूतः भवति। कस्य? आटः। अतः अपवादत्वात् निरवकाशत्वेन अपवादत्वात् आटं बाधित्वा ङेः आम् क्रियते। आडागम अनन्तरम् अर्थात् आम् कृतः आट् क्रियते। आटस्य इति वृद्धिः बहुश्रेयसी आम्। प्रथमतः आम् अपवादत्वात्, तदनन्तरम् आडागमः आटस्य वृद्धिः। वृद्धौ परादिवद्भावेन अन्तादिवच्च योऽयमेकादेशः सः पूर्वस्य अन्तवत् स्यात्, परस्य आदिवत् स्यात्। परादिवद्भावेन ङत्वात् कस्य? आमः। ङत्वात् आम् भवति किल, अर्थात् प्रथमत एव आट् भवतु। भवता किमुक्तं? निरवकाशत्वात् अपवादत्वमित्युक्तम्। आटाव्यवधानादिति किल पूर्वमुक्तम्। इदानीं मया पृच्छ्यते आट् भवतु, आटश्च वृद्धिः, परादिवद्भावेन ङत्वात् आम् भवति किल। अतः निरवकाशत्वं कथं? यदि निरवकाशत्वं नास्ति आमः अपवादत्वं कथम् इति प्रश्नः। तथा शङ्का कर्तुं न शक्यते। कुतः? अचः परस्मिन् पूर्वविधौ। तत्र पूर्वविधौ इत्यत्र द्विधा समासः उक्तः, पूर्वं प्रतिपादितं वर्तते, स्मर्यते इति मन्ये। पूर्वस्य विधिः पूर्वविधिः पूर्वस्य विधौ कर्तव्ये। पंचमी समासोऽपि वर्तते। पूर्वस्मात् विधिः पूर्वविधिः पूर्वस्मात् परस्य विधौ कर्तव्ये। अजादेशः स्थानिवद् भवति। अतः स्थानिवद्भावात् वृद्ध्युत्तरमपि, वृद्धिः नाम आटश्च, आटाव्यवधानम् अस्त्येव। अतः निरवकाशत्वात् आमः अपवादत्वम्। तदप्राप्तियोग्ये अचारितार्थ्यं येन नाप्राप्तिन्यायस्य बाधकता बीजम्। तदप्राप्तियोग्ये, तच्छब्देन कस्य ग्रहणम्? उत्सर्गस्य। उत्सर्ग अप्राप्तियोग्ये यत्र अचारितार्थ्यं चारितार्थ्याभावः तत्रैव येन नाप्राप्तं न्यायः प्रवर्तते। प्रकृते तथा नास्ति। अतः निरवकाशत्वात् अपवादत्वं वक्तव्यम्। अत्र शङ्का क्रियते ङेरां नद्यां नीभ्यः इति आम् आदेशः। भवता किमुक्तम्? आम् आट् अनयोः बाध्यबाधकभावः इति। आम् आदेशः भवति, आट् आगमः भवति। आगम आदेशयोः विरोधः कथम् इति चेत् आगम आदेशयोरपि विरोधः अर्थात् बाध्यबाधकभावः भाष्यारूढः। कुत्र इत्युक्तौ अपवादो नुक् दीर्घत्वस्य इत्युक्तं भाष्ये। कुत्र? दीर्घोकितः इति सूत्रभाष्ये किमुक्तम्? अपवादः नुक् दीर्घत्वस्य, नुक् दीर्घः एकः आगमः अपरः आदेशः। अतः आगम आदेशयोरपि विरोधः भाष्यारूढः। कथम् उपपाद्यते? दीर्घोकितः
अस्य सूत्रस्य को वार्थः? अकितः अभ्यासस्य यङि यङ्लुकि च दीर्घः विधीयते। एकम् उदाहरणम्। अटाट्यते, अटधातोः यङ्, अजादेर्द्वितीयस्य संयङोः द्वित्वं कृतम्, अटट्य। इदानीं दीर्घोकितः अकितः अभ्यासस्य दीर्घः अटाट्यते। एवं रीत्या तस्य उदाहरणानि वर्तन्ते। नुगतोऽनुनासिकान्तस्य इति अन्यत् सूत्रम्। तस्य को वार्थः? अनुनासिकान्तस्य अङ्गस्य यः अभ्यासः अदन्तः तस्य नुगागमः विधीयते। यं यं यते, यम संयङोः अर्थात् तत्र यङ् अनन्तरं धातोरेकाचो हलादेः क्रियासमभिहारे यङ्, तदुत्तरं संयङोः द्वित्वम्। अत्र य यम्यते किमस्ति? नुगतोऽनुनासिकान्तस्य अनुनासिकान्तस्य अङ्गस्य यः अभ्यासः, अभ्यासः य अदन्तः तस्य नुगागमः कृतः, नुक्। इदानीम् अयं कित्, अत्रापि दीर्घः प्राप्नोति। तद्वारणाय किमुच्यते? दीर्घोकितः अकितः इत्युक्तम्। अत्र निरवकाशत्वात् दीर्घं बाधित्वा नुगागमः कृतः। यदा नुगागमः कृतः तर्हि कथं वर्तते? यन् यन् यम्यते, अजन्तत्वं नास्ति। यदि अजन्तत्वं नास्ति तर्हि दीर्घस्य प्राप्तिरेव नास्ति। यदि दीर्घः प्रवर्तेत तद्वारणाय अकिद्ग्रहणम् आवश्यकं स्यात्। इदानीम् अकिद्ग्रहणं यर्थं सत् किं ज्ञापयति? अभ्यासविकारे बाध्यबाधकभावः नास्ति इति परिभाषां ज्ञापयति। एवञ्च नुगपेक्षया परत्वात् दीर्घे प्राप्ते अकिद्ग्रहणसामर्थ्यात् पूर्वं नुकि ततः दीर्घस्य प्राप्तिः नास्ति। अनेन भाष्येन किं लभ्यते? आगम आदेशयोरपि अपवादत्वं लभ्यते। एवञ्च नद्यामः आडपवादत्वेन अपवादप्रवृत्त्युत्तरम् उत्सर्गस्य आटः प्रवृत्तिः कथम् इति प्रश्नः। आडपवादः भवति, आम् आम् प्रवृत्तः, तदनन्तरम् उत्सर्गस्य आटः प्रवृत्तिः कथम् इति प्रश्नः। अत्र समाधानमुच्यते तक्रकौण्डिन्यन्यायः एवं माठरकौण्डिन्यन्यायः। तक्रकौण्डिन्यन्यायविषयकः अयं येन नाप्राप्तन्यायः। येन नाप्राप्ते यो विधिरारभ्यते स तस्य बाधको भवति। तक्रकौण्डिन्यन्यायविषयकः। कथं? सर्वेभ्यः ब्राह्मणेभ्यः दधिदीयतां तक्रं कौण्डिन्याय इति। सर्वेभ्यः दधिदीयतां तक्रं कौण्डिन्याय, कौण्डिन्योऽपि ब्राह्मणः तस्य तक्रं दीयताम् इति। अर्थात् तक्रदानोत्तरं तक्रदानात् पूर्वं वा दधिदानस्य सम्भवः अस्ति, तथापि सत्यपि सम्भवे बाधनं भवति। अतः तक्रदानानन्तरं वा तक्रदानात् पूर्वं वा दधिदानं नैव युज्यते। अयं येन नाप्राप्तन्यायस्य विषयः। अर्थात् येन नाप्राप्तन्यायस्य सत्यपि सम्भवे बाधनं भवति इति बाधकता बीजम्। ततः अन्यः लौकिकन्यायः वर्तते। सर्वे ब्राह्मणाः भुज्यन्ताम् माठरकौण्डिन्यौ परिवेविशाताम् इति। अर्थात् सर्वदा निर्वकाश विषयः अयं न्यायः। निर्वकाशाः विधयः सावकाशान् विधीन् बाधन्ते। प्रथमतः
माठरकौण्डिन्ययोः भोजनं नास्ति। तदुत्तरं यदि तेषामिच्छा वर्तते तर्हि प्रवर्तन्ते माठरकौण्डिन्यादयः, नो चेत् न प्रवर्तन्ते। अर्थात् बाधक प्रवृत्त्युत्तरं यदि अर्थात् सति संभवे उत्सर्गः प्रवर्तते। येन न प्राप्तं न्यायविषये तथा नास्ति। एवञ्च प्रकृते आमाबाधेपि येन न प्राप्तं न्यायेन नास्ति, बाधेपि तत्प्रवृत्त्युत्तरम् उत्सर्गस्य आटः प्रवृत्तिः भवत्येव। अयं विशेषः। तक्रकौण्डिन्यन्यायविषयकः येन न प्राप्तं न्यायः, माठरकौण्डिन्यन्यायविषयकः निरवकाशाः विधयः सावकाशान् विधीन् बाधन्ते इति न्यायः। तदप्राप्तियोग्ये अचारितार्ध्यं येन न प्राप्तन्यायस्य बाधकता बीजम्। एतन्न्यायविषयः अपवादपदार्थः। एतत् सर्वं किमर्थमुच्यते? तत्र अपवादः एकः, बाधकः अन्यः। अपवादोऽपि बाधक एव, परन्तु बाधकः अपवादपदवाच्यः नैव भवति। अयं विशेषः। उभयोः न्याययोः विषयविभागः। एवञ्च येन प्राप्तन्यायेन यः उच्यते सः अपवादः आद्ये सत्यपि संभवे बाधनं भवति। नाम अपवादप्रवृत्त्युत्तरम् उत्सर्गस्य प्रवृत्तिः न भवति। द्वितीये माठरकौण्डिन्यन्यायः, बाधक अपवादः नास्ति, बाधकप्रवृत्त्युत्तरम् उत्सर्गस्य यदि प्राप्तिः तर्हि प्रवर्तते। अतएव गुणो यङ् लुकोः इति सूत्रे भाष्ये किमुक्तम्? न गणेः एत्वम् अपवादत्वात् हलादिशेषं बाधते इत्युक्तम्। ई च गणः गणेरीत्वम् अपवादत्वात् हलादिशेषं न बाधते। अर्थात् अत्र अपवादपदार्थः अन्यः। तदुत्तरं किं तर्हि अनवकाशत्वात् इत्युक्तम्। अर्थात् अपवादपदार्थः अन्यः, बाधकपदार्थः अन्यः। तत्रैव सूत्रे भाष्ये अभ्यासविकारेषु अपवादाः उत्सर्गान् न बाधन्ते इति किल काचित् परिभाषा। तस्याः परिभाषायाः फलनिरूपणावसरे गणेरेत्वम् अपवादत्वात् हलादिशेषं बाधते इत्युक्तम्। तदुत्तरं न गणेरेत्वम् अपवादत्वात् हलादिशेषं बाधते किं तर्हि अनवकाशत्वात् इति तदुत्तरमुक्तम्। अर्थात् अपवादपदार्थः अन्यः, अनवकाशत्वात् यत्र बाधकत्वं स च पदार्थः अन्यः इति। अलोञ्च्य परिभाषैकवाक्यतया ई च गणः ईत्वं कस्य भवति? गण रूप अभ्यासाञ्च्यस्य ईत्वम्। एवमर्थः तस्य सूत्रस्य। हलादिशेषेण गण णकार निवृत्तौ तर्हि गण रूप अभ्यासाञ्च्यस्य ईत्वम् इत्युक्तं किल? तर्हि नकारस्य यदि निवृत्तिः तर्हि ईत्वम् अनवकाशं भवेत्। अनेन येन न प्राप्तिन्यायेन बाधस्थलीय व्यवस्थापेक्षया निरवकाशत्वेन बाधस्थलीय व्यवस्था अन्या। एवं रीत्या उभयोः भेदः सिद्धः। अर्थात् येन न प्राप्तन्यायेन बाधः एकविधः, निरवकाशत्वात् बाधकत्वम् अन्यत्। उभयोरपि भिन्न विषयत्वम्
प्रकृते किम् आयातमिति पश्यामः। आम् आट् आमः अनवकाशत्वात् बाधकत्वम्। एवञ्च यदा अनवकाशत्वात् बाधकत्वं तदानीम् आमः प्रवृत्त्युत्तरं यदि उत्सर्गस्य प्राप्तिरस्ति चेत् तर्हि भवत्येव, अतः आडागमः प्रवर्तते। पादः पत् इति सूत्रे किमुक्तं? शब्दान्तरप्राप्त्या अनित्ययोः आडामोः आट् आम् शब्दान्तरस्य प्राप्नुवन् विधिः अनित्यः, उभयोरपि अनित्यत्वम्। आडामोः मध्ये किमुक्तं? परत्वात् आम् इत्युक्तं भाष्ये। आमि कृते शब्दान्तरप्राप्त्या आट् अनित्यः, आटि कृते निर्दिश्यमानस्य ङेः आटाव्यवधानात् अप्राप्तिः स्वतः अनित्यत्वम्। अनेन भाष्येन विरोधः आगच्छति किल? परत्वात् आम् इत्युक्तं, परन्तु भवता किमुच्यते? अनवकाशत्वात् इत्युच्यते किल? इत्युक्तौ सर्वमपि भाष्यं सिद्धान्ति भाष्यम् इति न। किञ्चित् एकदेशी भाष्यं वर्तते, किञ्चित् पूर्वपक्षि भाष्यं वर्तते। इदम् एकदेशी भाष्यम् इति नागेशेन स्पष्टम् उल्लिखितं वर्तते। कुमारी शब्दः नित्यस्त्रीलिङ्गः। कुमारीम् आत्मनः इच्छति। आत्मनः सुप आत्मनः क्यच्, क्यच् प्रत्ययः। कुमारीव आचरति इत्यर्थे क्विप् सनाद्यन्ताः धातवः अनेन सूत्रेण धातुत्वं, ततः कर्तरि क्विप्। कुमारीम् इच्छति आत्मनः, कुमारीव आचरति। इदानीं पुंसि कुमारी शब्दात् सुप्रत्ययः। पूर्वतनः कुमारी शब्दः नित्यस्त्रीलिङ्गः। अयं पुंस्यपि वर्तते, पुंसि वर्तते। हलिङ्याप् सुलोपः कुमारी इति रूपं, तत्रापि कुमारी अत्रापि कुमारी। क्विबर्धं प्रति ण्यन्तस्य उपसर्जनत्वात् गोस्त्रियोरुपसर्जनस्य उपसर्जनं भवति किल? स्त्री प्रत्ययान्तः भवति, अतः ह्रस्वः कुतो न भवति इति नैव शङ्कनीयम्। कुतः? एकविभक्ति च पूर्वनिपाते इति शास्त्रविहितमेव उपसर्जनत्वं प्रकृते ग्राह्यं। लौकिकं यत् अप्राधान्यरूपं वर्तते तस्य अत्र ग्रहणं नास्ति। अतः शास्त्रीयम् उपसर्जनत्वं प्रकृते नास्ति इति गोस्त्रियोरुपसर्जनस्य इति ह्रस्वस्य प्राप्तिः कुत्र? कुमारी इत्यत्र प्राप्तिः नास्ति। अचिश्नुधातु भ्रुवां युवोर्यं ववङ्गौ इति सूत्रस्य व्याख्यानम्। युवोः इश्च वुश्च यू द्वन्द्वः, तयोः युवोः श्नुश्च धातुश्च भ्रूश्च पुनः अयमपि द्वन्द्वः। श्नु इति प्रत्ययः, प्रत्ययग्रहणपरिभाषया प्रत्ययान्तस्य ग्रहणं। श्नु प्रत्ययान्तः। युवोः धातोः विशेषणं, विशेषणत्वात् तदन्तविधिः। इकारान्तः उकारान्तः यः धातुः इति। अंगस्य इति अधिक्रियते। अंगाधिकारेण प्रत्यये परे इत्यर्थः लभ्यते। एवञ्च श्नु प्रत्ययान्तस्य एवं यवर्णोवर्णान्तस्य धातोः भ्रू इत्यस्य च अंगस्य यं ववङ्गौ स्तः अजादौ प्रत्यये परे अयमर्थः लभ्यते। अत्र आक्षेपः क्रियते भ्रू शब्द विषये। ऊं च गमादीनाम् अनेन वार्तिकेन भ्रू शब्दः निष्पाद्यते। एवञ्च क्विबन्तस्य भ्रू शब्दस्य वार्तिक निष्पन्नस्य
धातुत्वं वर्तते अर्थात् भ्रमधातोः क्विप्च इति सूत्रेण कर्तरि क्विपि ऊञ्च गमादीनामिति वक्तव्यम् उपधायाः ऊभावे चकारात् अनुनासिकलोपे भ्रूः इति रूपम् अस्य धातुत्वादेव धातुत्वं वर्तते अतः कर्तरि क्विप् धातुत्वादेव सिद्धे भ्रमधातोः निष्पन्नः अयं भ्रूग्रहणं व्यर्थं किल इति शंका जायते तस्य समाधानमुच्यते भ्रूशब्दः अव्युत्पन्नं प्रातिपदिकम् अथवा भ्रमेश्च डूः इति औनादिकः डू प्रत्ययः भ्रमेश्च डूः औनादिक डू प्रत्ययान्तत्वात् भ्रूशब्दस्य धातोः पृथग्ग्रहणम् औनादिक प्रत्ययान्तः अथवा अव्युत्पन्नं प्रातिपदिकं यथा कथञ्चित् अत्र समाधानं वक्तुं युज्यते अत्र एकः न्यायः सामानाधिकरण्येन अन्वयः संभवति यदि सामानाधिकरण्येन अन्वयः संभवति तर्हि संभवति सामानाधिकरण्ये वैयधिकरण्येन अन्वयः अन्याय्यः प्रकृते युवोः धातोः सामानाधिकरण्येन अन्वयः इवर्णोवर्णान्त धातोः इत्यर्थः वैयधिकरण्येन यदि अन्वयः तर्हि धातोरवयवः यः इवर्णः धातोरवयवः यः उवर्णः इति यदि वैयधिकरण्येन अन्वयः तदानीं क्षिपति क्षिपधातुः अत्र वैयधिकरण्येन यदि अन्वयः स्वीक्रियेत धातोरवयवः इकारः वर्तते तर्हि अत्रापि इयं प्राप्नुयात् अतः वैयधिकरण्यस्य अन्याय्यत्वेन संभवति सामानाधिकरण्ये इवर्णान्तः यः धातुः उवर्णान्तः यः धातुः एवमेव वक्तव्यं प्रकृते क्षिपधातुस्थले धातोः इवर्णान्तत्वं नास्ति अतः इयङः आपत्तिः नास्ति अंगाधिकारे तदन्तविधिः इष्यते एवञ्च भ्रूशब्दान्तस्य अंगस्य भ्रूशब्दस्य एवं तदन्तस्य अंगस्य इति अर्थद्वयं भ्रूः भ्रवौ तत्रापि भवति सुभ्रवौ तत्रापि उवङ् सिद्ध्यति कस्य उवङ् कस्य इयङ् इति प्रश्नः स्थानत आन्तर्यात् तालुस्थानकस्य इवर्णस्य तादृशः इयङ् ओष्ठस्थानकस्य उवर्णस्य तादृश एव उवङ् यदि इवोः इति पदं नास्ति तर्हि वव्रु ये वव्रे ऋकारस्यापि रुवर्णस्यापि इयङ् प्रसज्येत अचेति मास्तु इत्युक्तौ युयात् प्रत्ययपरत्वं वर्तते यात् या तदानीम् अत्रापि इयङ् प्रसज्येत अतः अचेति अपेक्ष्यते एवं प्रत्यये इत्यपि अपेक्ष्यते उभयोरपि ग्रहणम् आवश्यकम् कुमारी शब्दः कुमारीमात्मनः इच्छति औ प्रत्ययः इयङ् कुमारी औ इयङि प्राप्ते ये रणैकाचो संयोगपूर्वस्य इति यणादेशः इति मूले उक्तं कौमुद्याम् इयङि प्राप्ते ये रणैकाच इति यन् इति अत्र शंका क्रियते काचित् परिभाषा वर्तते धातोः कार्यमुच्यमानं तत् प्रत्यये भवति इति तस्य को वार्थः धातुद्देश्यकं कार्यम् अर्थात् धातुमुद्दिश्य यत् कार्यं विधीयते तत् कार्यं
धातुत्वावच्छिन्न उद्देश्यता निरूपित विधेयताश्रये प्रत्यये परे भवति। धातुमुद्दिश्य यः प्रत्ययः विहितः तस्मिन् परे भवति इति। यथा कंसपरिमृड्भ्यां क्विबन्तात् कंसपरिमृज् शब्दात् भ्यां प्रत्ययः तस्य धातुविहित प्रत्ययत्वं नास्ति। कंसपरिमृज् अतः मृजेर्वृद्धिः इति वृत्तेः आपत्तिः नास्ति। कंसपरिमृज् तस्य धातुत्वमस्ति वा? नास्ति। अतः अत्र मृजेर्वृद्धेः प्राप्तिः नास्ति। धातोः कार्यमुच्यमानम् इति या परिभाषा वर्तते तस्याः अनित्यत्वम्। अतः इयङादिविधौ इयं परिभाषा न प्रवर्तते। यदि इयं परिभाषा नित्या स्यात् तर्हि को दोषः? सुधी शब्दः। सुपि परे अनया परिभाषया एरणैकाचो संयोगपूर्वस्य इति यनादेशस्य प्रवृत्तिः न भवेत्। तर्हि यनादेशस्य अप्राप्त्या यनादेशस्य प्राप्तिरेव नास्ति। कुत्र? सुधी औ इत्यादौ न भूसुधियोः यनादेशनिषेधः व्यर्थः स्यात्। प्राप्तिपूर्वकः निषेधः प्राप्तिरेव नास्ति। यदि प्राप्तिः नास्ति तर्हि निषेधः व्यर्थः स्यात्। अतः अस्याः परिभाषायाः अनित्यत्वम्। अनित्यत्वादेव कुमार्यौ इत्यादौ धातूद्देश्यक प्रत्ययपरत्वाभावेन कथम् इयङः प्रवृत्तिः इति शङ्का निरस्ता। न भूसुधियोः इत् इयं घटित निर्देशः सुधियोः इति अयं निर्देशोऽपि अस्याः परिभाषायाः अनित्यत्वे प्रमाणम्। अन्यत् सूत्रम् एरणेकाचो संयोगपूर्वस्य इति यणादेशविधायकम् इदं सूत्रम्। युनो यण् इति सूत्रात् यण् इति पदम् अनुवर्तते। येः षष्ट्यन्तं पदम्। श्नुधातु भ्रुवाम् इति किल समस्तं तत्र। ततः एकदेशः धातोः इत्यनुवर्तते। तस्य आवृत्तिः धातोः एकम् अवयवषष्ट्यन्तं धात्ववयव, अन्यत् स्थानषष्ट्यन्तं धातोः स्थाने। येः इति धातोरित्यस्य विशेषणं। विशेषणत्वात् तदन्तविधिः इवर्णान्तस्य धातोः इति। एवम् अवयवषष्ट्यन्तः धातुः धातोरिति तदपि वर्तते। असंयोगपूर्वस्य इत्यत्र संयोगांशे अवयवषष्ट्यन्त धातोः इति यद्वर्तते तत् कुत्र अन्वेति? संयोगांशे अन्वेति। तर्हि धात्ववयवसंयोगपूर्वः यस्मात् सः धात्ववयवसंयोगपूर्वः न धात्ववयवसंयोगपूर्वः नाम तद्भिन्नः असंयोगपूर्वः तस्य असंयोगपूर्वस्य। एतत् इवर्णस्य विशेषणम्। अङ्गस्य इति अधिक्रियते। इदानीं स्थानषष्ट्यन्तधातोः इति वर्तते किल? स्थानषष्ट्यन्तधातुना विशेष्यते अङ्गस्येति तदन्तविधिः। एवञ्च अनेकः अच् यस्य सः अनेकाच् एरणेकाचो संयोगपूर्वस्य अनेकाचः इति वर्तते किल? अनेकः अच् यस्य सः अनेकाच् तस्य अङ्गाक्षिप्तप्रत्यय विशेषणं तदादिविधिः। एवञ्च प्रत्यये इति अजादौ प्रत्यये धात्ववयवसंयोगपूर्वः न भवति यः इवर्णः तदन्तः यः धातुः तदन्तस्य अनेकाचः अङ्गस्य यणादेशः भवति। कदा? अजादौ प्रत्यये परे अचि प्रत्यये
अजादौ प्रत्यये परे। एवं रीत्या पूर्वोक्त रीत्या विशेष्य विशेषण भाव बलात् एतादृशः सूत्रार्थः फलति। धात्ववयव संयोग पूर्वः न भवति इत्युक्तं वृत्तौ, अर्थात् असंयोग पूर्वः इति प्रसज्य प्रतिषेधः इति भ्रमः स्यात्। धात्ववयवः न भवति इति नयः क्रियान्वयः इति भ्रम वारणाय किमुक्तं शेखरे पर्युदासपरतया व्याख्यानं कृतम्। कथं व्याख्यातं? धात्ववयव संयोग पूर्व भिन्न धात्ववयव संयोग पूर्व भिन्नः इति। तद्भिन्नः तत्सदृशः तत्र ग्राह्यः पर्युदासन्यायेन। एवञ्च धात्ववयव संयोग पूर्व भिन्नः धात्ववयव संयोग पूर्व सदृशः कः भवति? धात्ववयव पूर्वः भवति। एवञ्च उदीयौ एतादृश रीत्या व्याख्यानेन उदीयौ तत्र यनादेशापत्तिः नास्ति। उदीयौ कथम्? उत्पूर्वकात् ईङ्गतौ इति धातुः, ततः क्विप् सर्वलोपी। इदानीम् औ प्रत्ययः उदी औ। अत्र धात्ववयव संयोग पूर्व भिन्नत्वं वर्तते ईङ्गतौ ई, परन्तु धात्ववयव पूर्वत्वं नास्ति। ईङ् इत्येव धातुः, अतः इवर्णस्य तत्र यणापत्तिः अत्र यणापत्तिः नास्ति, इयङादेशः सिद्ध्यति। अचिष्णुधातुभ्रुवाम् इति सूत्रमस्ति किल, तस्मात् सूत्रात् येः इति पदम् अनुवर्तते। तेनैव अनुवर्तते किल एरणेकाचः इति सूत्रे पुनः येः इति ग्रहणं किमर्थम् इति प्रश्नः। तस्य समाधानमुच्यते असंयोगपूर्वग्रहणं यवर्णविशेषणं यथा स्यात् अंगविशेषणं माभूत् इति। तदर्थं येः इत्युक्तम्। असंयोगपूर्वग्रहणं यवर्णविशेषणं न तु अंगविशेषणं। तेन कुत्र दोषः वार्यते? यवक्रियौ अत्र अतिप्रसङ्गः नास्ति, नाम यणापत्तिः नास्ति। कथं? यवान् क्रीणातीति यवक्रीः, ततः औ प्रत्ययः यवक्री औ। असंयोगपूर्वग्रहणस्य यदि असङ्गविशेषणत्वं तर्हि अंगं यवक्री, अतः धात्ववयव संयोग पूर्व भिन्नत्वेन अंगस्य एरणेकाचः इति यनादेशः प्रसज्येत। यवक्री धात्ववयव संयोग पूर्व भिन्नत्वेन अंगविशेषणत्वे यनादेशः प्रसज्येत। असंयोग पूर्वग्रहणस्य यदि इवर्णविशेषणत्वं तर्हि क्री किल संयोगपूर्वत्वमेव वर्तते, अतः यणापत्तिः नास्ति। एतत् प्रयोजनम्। पुनः आक्षेपः क्रियते। अत्र सूत्रे यदि येः इति पदं न स्यात् तर्हि पूर्वसूत्रात् युवोः सम्पूर्णम् अनुवर्तेत। तथा सति लुलुवतुः लुलू अतुस्, अत्रापि यन् प्रसज्येत उकारस्यापि तन्निवृत्त्यर्थं येः इति सार्थकमेव किल इति चेत् तस्य समाधानमुच्यते। अत्र सूत्रे यदि इवोः इत्यस्य अनुवृत्तिः स्यात् तर्हि अनेनैव यनादेशः सिद्ध्यति। पुनः उवर्णस्य यनादेश संपादनाय ओस्सुपि इति सूत्रं किमर्थम्? तद्यर्थं सत् नियमाय कल्पते। कथं नियमः? उवर्णान्तस्य चेत् तर्हि सुप्येव इति नियमः। लुलुवतुः तत्र सुप् वा तिङ् वा? तिङ् सुपरत्वेन नास्ति। परस्मैपदानां नलतुस् स्थलतुस् अतुस् आदेशः। पुनः
आक्षेपः क्रियते भवता योऽयं नियमः उक्तः तथैव वक्तव्यम् इति राजाज्ञा वा मया उच्यते सुपि चेत् उवर्णान्तस्य इति विपरीतनियमापत्तिः अनिष्टप्रसङ्गः इति चेत् विपरीतनियमापत्तिः नास्ति। कुतः सुधियौ तत्र यणापत्तिवारणाय किं सूत्रमुक्तं न भूसुधियोः इति यणादेशनिषेधकं सूत्रमुक्तं। यदि विपरीतनियमः तर्हि उवर्णान्तत्वाभावेन सुधी शब्दस्य नियमेनैव यन् व्यावृत्तिः संभवति तर्हि न भूसुधियोः इति निषेधस्य वैयर्थ्यं स्यात्। गतिकारकेतरपूर्वपदस्य यन्नेष्यते इति किल मूलं गतिकारकपूर्वपदस्य यन्निष्यते गतिकारकेतरपूर्वपदस्य यन्नेष्यते येरणेकाचो संयोगपूर्वस्य इति सूत्रे भाष्ये किमुक्तं गतिकारकपूर्वस्यैवेष्यते इति पठितं। तस्य फलितार्थकथनमेव मूले किमुक्तं गतिकारकेतरपूर्वपदस्य यन्नेष्यते इति। गतिकारकपूर्वस्यैव इत्युक्तं किल तत्र एवकारः नियमाय कल्पते। कथं नियमः सपूर्वस्य चेत् गतिकारकपूर्वस्यैव इति। तेन नियमेन गतिकारकपूर्वभिन्नस्य यन् न भवति इत्यर्थः फलति। अर्थात् गतिकारकपूर्वभिन्नः तत्सदृशः कः भवति सपूर्वपद एव भवति। एवञ्च पर्युदासन्यायेन तद्भिन्नस्य तत्सदृशस्य कस्य ग्रहणं सपूर्वपदस्यैव ग्रहणं। निन्यतुः तत्र किमुक्तं सपूर्वपदस्य चेत् एवं किल तत्र नियमः पूर्वमुक्तः अतः नियमशरीर कुत्र सपूर्वपदस्यैव ग्रहणेन निन्यतुः नियमशरीर प्रविष्टतया निनी अतुस् नियमशरीरे प्रविष्टः नियमशरीर प्रविष्टत्वेन कस्य भवति गतिकारकपूर्वस्यैव भवति। गतिकारकपूर्वत्वं नास्ति अतः एरणेकाचः इति यणादेशः तत्र कुत्र निन्यतुः इत्यत्र सिद्ध्यति। यदि नियमेन व्यावर्त्यते तर्हि तत्र यणादेशः न भवेत्। अतः गतिकारकपूर्वस्यैव इष्यते गतिकारकपूर्वस्य निन्यतुः अत्र सपूर्वपदस्य चेत् गतिकारकपूर्वस्यैव अत्र नियमस्य प्रवृत्तिः नास्ति इति एरणेकाचः इति यणादेशः अत्र सिद्ध्यति। गतिकारकेतरपूर्वपदस्य इति वार्तिके गतिपदेन नित्यं क्रीडा जीविकयोः इति नित्याधिकारस्थः एवं कुगतिप्रादयः इति सूत्रविहितः गतिसमास एव प्रतिपदोक्तत्वात् गृह्यते इति केचन वदन्ति। तत्तु न युज्यते। कुतः भाष्ये किमुक्तं गतिकारकपूर्वस्यैव इष्यते इत्यत्र पूर्वपदग्रहणं नास्ति। अतः समासोपस्थितेः अभावेन विशिष्टरूपोपादान विषय प्रतिपदोक्त परिभाषायाः प्रकृते प्रवृत्तिः नास्ति। परिभाषायाः प्रवृत्तिरेव नास्ति। अयम् अत्र वक्तव्यः अंशः। कः लाक्षणिकत्वेन अभिमतं प्रतिपदोक्तत्वेन अभिमतं च यत् शास्त्रद्वयं तादृश शास्त्रद्वयीय विधेयतावच्छेदक रूपावच्छिन्न उद्देश्यताकत्वं लक्षण प्रतिपदोक्त परिभाषायाः प्रवृत्तौ लिंगम्। यथा तत्पुरुष समासे तृतीयाद्यन्तस्य पूर्वपदस्य स्वर विधायके सूत्रं किं तत्पुरुषे तुल्यार्थ तृतीय सप्तम्युपमान
एवं तस्य लाक्षणिकत्वेन प्रतिपदोक्तत्वेन च अभिमतं यत् शास्त्रद्वयं विशेषणं विशेष्येन बहुलम् एवं तृतीया तत्कृतार्थेन इति शास्त्रद्वयं। तर्हि किम् आगतम् अत्र? तदीय विधेयतावच्छेदकं किं भवति? विधेयः तत्पुरुषः, विधेयतावच्छेदकं तत्पुरुषत्वं, तद्रूपावच्छिन्नोद्देश्यतावच्छेदकत्वं, तद्रूपावच्छिन्नोद्देश्यताकत्वं कुत्र वर्तते? तत्पुरुषे तुल्यार्थ इति पूर्वम् उक्तं सूत्रं तत्र वर्तते। तत्र इयं परिभाषा प्रवर्तते। गतिकारकेति वर्तिके पूर्वपदग्रहणं यदि वर्तेत, यदि स्यात्, तर्हि समासस्य उपस्थितिः भवति। तर्हि तत्र लाक्षणिकत्वेन प्रतिपदोक्तत्वेन च अभिमतं शास्त्रद्वयं, लाक्षणिकत्वेन प्रतिपदोक्तत्वेन च अभिमतं शास्त्रद्वयं किं भवति? एकम् अनेकमन्यपदार्थे कुगति प्राधयः तदीय विधेयतावच्छेदक समासत्वावच्छिन्नोद्देश्यताकत्वस्य गतिकारके इत्यत्र सत्वेन अस्याः परिभाषायाः उपस्थितौ प्रधीः प्रतिपदोक्तगतिसमासे एव यनादेशः स्यात्। प्रकृष्टा धीः न तु प्रकृष्टा धीः यस्य लाक्षणिक बहुव्रीहि समासे न स्यात्। प्रध्यै इति न स्यात्। बहुव्रीहि समासाभिप्रायेण प्रध्यै यदि भाष्योदाहरणं वर्तते तत् असंगतं स्यात्। तथा च गतिकारके इत्यत्र पूर्वपदग्रहणाभावेन समासोपस्थितिः नास्ति। समासत्वरूप विधेयतावच्छेदकावच्छिन्न उद्देश्यतावत्कत्वस्य अभावात् लक्षण प्रतिपदोक्त परिभाषायाः प्रवृत्तिः नास्ति। अतः बहुव्रीहि समासाभिप्रायेण प्रयुक्तः प्रध्यै इति भाष्य प्रयोगः संगच्छते। प्रध्यै ब्राह्मण्यै इति शुद्धाधीः इति विग्रहे शुद्धधियौ तत्र कारकत्वं नास्ति। कुतः? असत्वभूतक्रियान्वयिनामेव कारकत्वं। शुद्धं ध्यायति तत्र असत्वभूतक्रियान्वयित्वेन कारकत्वात् तत्र यन् भवत्येव अयं विशेषः। अत्र आक्षेपः भवति गतिकारकेतर पूर्वपदस्य यन्नेष्यते इत्युक्तं दुर्धियः वृश्चिकभियः, दुर्धियौ वृश्चिकभियौ यन् कुतो न भवति? कथं यनः प्राप्तिः? दुर्ध्यायन्ति दुष्टाधीः येषां वृश्चिकाद्भिः इति विग्रहाभिप्रायेण अयम् आक्षेपः। तस्य समाधानमुच्यते दुस्थिताधीः इति। दुस्थिताधीः येषां प्रादिभ्यो धातुजस्य लोपो वाचोत्तरपदलोपः अनेन बहुव्रीहिः उत्तरपदलोपः। दुर् इत्यस्य धीशब्दं प्रति गतित्वं नास्ति। अतः दुःशब्दोपात्त दुष्टत्वस्य स्थितिक्रियाविशेषणत्वं यत्क्रियायुक्ताः प्रादयः तं प्रत्येव गत्युपसर्गसंज्ञाः। एवञ्च प्रकृष्टाधीः इति विग्रहे प्रशब्दार्थः प्रकर्षः धीशब्दोपात्त धात्वर्धे विशेषणमिति तत्र यणादेशः भवत्येव। वृश्चिकभिः तत्र वृश्चिकभिः हेतुत्व अविवक्षायां संबंध सामान्ये षष्ठी वृश्चिकस्य भीः हेतुत्व विवक्षायां भीत्रार्थानां भय हेतुः अनेन सूत्रेण अपादान संज्ञायां पंचमी विभक्तिः। भीत्रार्थानां प्रयोगे भय हेतुत्वेन विवक्षितः अपादान संज्ञः। एवञ्च हेतुत्व प्रकारक बोधे हेताविति तृतीया प्राप्नोति तद्बाधनार्थं भीत्रार्थानाम् इति सूत्रम्। बुद्धिकृत अपादानत्वम् आश्रित्य इदं सूत्रं
एतेन सूत्रेण साकम् अन्यानि सूत्राण्यपि भाष्ये प्रत्याख्यातानि। अतः अत्र वृश्चिकात् भीः इति तु न वक्तव्यं, किन्तु वृश्चिकस्य भीः। अतः यदि वृश्चिकात् तर्हि कारकपूर्वत्वेन यण् दुर्वारः स्यात्। बुद्धिकृत अपादानत्वम् आश्रित्य भीत्रार्थानाम् इति सूत्रं प्रत्याख्यातं भाष्ये। अस्मिन् पक्षे शेषत्वविवक्षायां षष्ठी विभक्तिः, सूत्रारम्भपक्षेऽपि भीत्रार्थानाम् इत्यस्य हेताविति तृतीया बाधकतया सार्थक्यं वर्तते। अतः तस्य सूत्रस्य सार्थक्यात् षष्ठी बाधकत्वकथनम् अयुक्तम्। तथा च तत्पक्षेऽपि शेषत्वविवक्षायां षष्ठी विभक्तिः प्रवर्तते। एवञ्च आरम्भ प्रत्याख्यानयोः फलभेदः नास्ति इति ग्रन्थकारस्य आशयः। सूत्रारम्भपक्षे भीत्रार्थानाम् इत्यस्य षष्ठी बाधकत्वं कैयटेनापि उपपादितं वर्तते। एवञ्च फल अभेदाय प्रत्याख्यानपक्षेऽपि षष्ठ्याः अप्रवृत्तिः अवश्यं वक्तव्या इत्यभिप्रायेण वृश्चिकस्य भीः इति आद्यं समाधानं परित्यज्य अभ्युच्चयेन समाधानान्तरमुक्तं वृश्चिकसम्बन्धिनी भीः उत्तरपदलोपः। उत्तरखण्डस्य सम्बन्धिनी शब्दस्य शाकपार्थिवादित्वात् लोपः। न भूसुधियोः सुष्ठु ध्यायतीति सुधीः एरणेकाचः इति यनादेशः प्रवर्तते। तन्निषेधाय न भूसुधियोः इति सूत्रम् आरब्धम्। अजादौ सुपि परे भूसुधियोः यनादेशः न भवति, अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति न्यायेन एरणेकाचः वो सुपि इत्यनयोरेव अयं निषेधः। तथा च सुध्युपास्यः इत्यत्र यन्निषेधस्य प्रवृत्तिः नास्ति, अथवा सुपीत्यनुवर्त्य अजादौ सुप्येव निषेधः, सुध्युपास्यः इत्यत्र निषेधस्य प्रसक्तिः नास्ति इति वक्तुं शक्यते। सखायमिच्छति सखीः सुप आत्मनः क्यच् सखी शब्दस्य निष्पत्तिः सखीय इति धातोः क्विप् अतो लोपे वलिलोपे तदुत्तरं वेरपृक्तस्य इति वलोपः तदुत्तरमेव वक्तव्यं। यदि पूर्वमेव वेरपृक्तस्य इति लोपः ततः अल्लोपे वल् परत्वाभावेन यलोपो न स्यात्। अल्लोपे यलोपे च कृते सखी इति जाते अचः परस्मिन् पूर्वविधौ अल्लोपस्य स्थानिवत्वे यनादेशः प्राप्नोति। क्वौलुप्तन्न स्थानिवत् इति स्थानिवत्व निषेधः। नो चेत् यनादेशे यलोपे सखयु यलोपे सख इति अनिष्टं रूपं स्यात्। क्यजन्तात् क्विपि निष्पन्न सखी शब्दस्य अंतर्वर्ति विभक्त्या पदत्वात् यनादेशे पदान्तविधौ कर्तव्ये न पदान्तद्विर्वचनवरे स्थानिवत्व निषेधः किल इति वक्तुं न शक्यते। कुतः क्यचि क्यङि वा सुबन्तं यदि पदं स्यात् तर्हि नान्तमेव इति न क्ये तत्र नियमः कृतः। सखी शब्दस्य नान्तत्वाभावेन पदत्वाभावात् न पदान्तेति स्थानिवत्व निषेधः, तत्र न पदान्तेति न स्थानिवत्व निषेधः। किन्तु पदचरमावयवे कर्तव्ये परपदस्थ अजादेशस्यैव स्थानिवत्व निषेधेन प्रकृते तदभावेन न तन्निषेधः। अर्थात् न पदान्त सूत्रेण न पदान्तद्विर्वचनवरे इति स्थानिवित्व निषेधस्य प्रवृत्तिः नास्ति इति। क्यजन्तात् क्विप्रत्ययः सखी सुप्रत्यये
एकदेशविकृतमनन्यवत् अन्यवत् न भवति। अतः अणङ्नित्वे भवतः। अत्र शङ्का जायते गौणमुख्ययोः मुख्ये कार्यसम्प्रत्ययः सखिशब्दार्थस्य अप्राधान्यम्, अतः अणङ्निद्वद्भावयोः प्रवृत्तिः कथम् इत्युक्तौ उच्यते गौणमुख्यन्यायः तन्मूलक अभिव्यक्तपदार्थाये इति न्यायश्च पदकार्यविषयकः। प्रकृते अणङ् वा निद्वद्भावो वा कस्य अनयोः प्रातिपदिककार्यत्वं न तु पदकार्यत्वम्। अतः एतद्विषये गौणमुख्यन्यायस्य प्रवृत्तिः नास्ति। अतः सखी तत्र अणङ् निद्वद्भावः केजन्तात् निष्पन्न सखी शब्दस्यापि सखा इति एवं रीत्या रूपसिद्धिः भवति।